श्रीसिद्धकुञ्जिका स्तोत्रम् शिव उवाच शृणुदेवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् न कवचम् नार्गला स्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम् कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवि देवानामपि दुर्लभम् गोपनीयम् प्रयत्नेन स्वयोनिः पार्वती मारणम् मोहनम् वश्यम् सम्भरोच्चाटनादिकम् पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमम् रसमन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै चेत् ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै